देवताभ्यः सर्वेभ्यो देवेभ्यो सर्वेभ्यो ब्राह्मणेभ्यो एतत् कर्म प्रधान देवताभ्यः श्री मृत्युंजय श्री महामृत्युंजय नमस्ते सांब सदाशिवाय भूत सहिताय श्रीमन्महागणाधिपतये नमः। ओम समगस्य गदान्तस्य कपियोगजगर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धर्मकेतुर्गणाध्यक्ष बालचन्द्रो गजानन द्वादशैतानि नामानि या पठे चुडयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे सेवा विघ्नस्तस्य न जायते शुक्लां वरदं देवं शशिवर्णं चतुर्भुजं